अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। संयुक्तराज्य अमेरिकीये राष्ट्रपतिपदनिर्वाचने ट्रम्प कमला हैरिस इत्यनयोः जयपराजयपरं प्रतीक्षते विश्वं। कतिचित् स्थानेषु मतगणना समारब्धा। महाराष्ट्र विधानसभा निर्वाचन रणे दिग्गजाः कुर्युः प्रचारं। राहुल गान्धी मल्लिकार्जुन खड्गे शरद पवारः उद्धव ठाकरे इत्येते अपि अद्य कुर्युः प्रचारं। तावत् अजित पवारस्य एनसीपी इति दलम् अद्य प्रकाशयेत् स्वीयं घोषणापत्रम्। मुडा इति प्रकरणे कर्णाटकराज्यस्य मुख्यमन्त्री सिद्धरामय्यः अद्य परिपृच्छार्थं समाहूतः। लोकायुक्तारक्षिणा असौ परिपृच्छार्थं समाहूतः। केंद्रीय मंत्री डॉक्टर जितेन्द्र सिंहः अद्य नवदिल्ल्यां राष्ट्रव्यापी डिजिटल जीवन प्रमाणपत्र इत्येतस्य तृतीयाभियानस्य कुर्यात् शुभारम्भं। देशस्य 800 नगरेषु नवम्बर मासान्तं यावत् प्रवर्तयिष्यते एतत् अभियानम्। प्रसिद्धा लोकगायिका शारदा सिन्हा इत्येषा गतदिने निधनतां गता। अद्य पार्थिवशरीरस्य अन्तिमदर्शनं भवेत्। पटनानगरे राजकीयसम्मानपुरस्सरं समाचरेत् अन्तिमसंस्कारः। अथ वार्ताः विस्तरेण। संयुक्त राज्य अमेरिका देशे राष्ट्रपतिपदाय निर्वाचनप्रक्रिया तत्र प्रवर्तमाना अस्ति। राष्ट्रपतिनिर्वाचने तत्र रिपब्लिकन् पार्टी इति दलस्य डोनाल्ड ट्रम्पः अथ डेमोक्रेटिक पार्टी इति दलस्य कमला हैरिस इत्येषा निर्वाचनसङ्गरे अस्ति। रिपब्लिकन् दलस्य परतया उपराष्ट्रपतिपदाय जेडी वेन्स् अथ डेमोक्रेटिक दलेन टिम् वॉल्स् इत्येषः प्रत्याशित्वेन उद्घोषितः आसीत्। कमला हैरिस वर्तमानकाले संयुक्तराज्य अमेरिका देशस्य उपराष्ट्रपतिः अस्ति। अपरत्र ट्रम्प जो बाइडेन च पूर्वं राष्ट्रपतिदायित्वं निभालितवन्तौ। तत्र 6 राज्येषु मतदानं सम्पन्नं जातमस्ति। स्विंग स्टेट्स जॉर्जिया इत्यत्र अपि निर्वाचनं सम्पन्नतां गतम्। एतावता प्राप्तायाः अनुमानपरायाः सूचनायाः अनुसारं ट्रम्प इत्येषः साउथ कैरोलिना इत्यत्र अग्रत्वं भजते अथ इंडियाना इत्यत्र अपि असौ अग्रे अस्ति। वस्तुतः मतदानप्रक्रियायाः अनन्तरं कुत्रचित् अधुना मतगणना अपि समारब्धा अस्ति। सर्वेपि परिणामस्य प्रतीक्षायां सन्ति। ध्येयं यत् संयुक्तराज्य अमेरिकायाः 50 राज्येषु अथ राजधानीं वाशिङ्ग्टन् डीसी इत्येतां समेत्य आहत्य 38,500 आसनानि तत्र सन्ति। मैसूरु नगरीय विकास प्राधिकरण प्रकरणे मुडा इत्येतस्मिन् लोकायुक्तारक्षिणा सिद्धरामय्या इत्येषः परिपृच्छार्थम् अद्य उपस्थाप्तुं कथितः अस्ति। इतः पूर्वं लोकायुक्तारक्षिणा अक्टोबर मासस्य 25 दिनाङ्के मुख्यमन्त्रिणः पत्नी पार्वती इत्येषा अपि परिपृच्छार्थं समाहूता आसीत्। अवधेयं यत् सिद्धरामय्या अथ तदीयपत्नी पार्वती इत्येषा 14 भूखण्डानाम् आवण्टने वञ्चनापरम् आरोपं सम्मुखीकरोति इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने नवदिल्ल्याम् आयोजिते प्रथमे एशियावर्तिनि बौद्धशिखरसम्मेलने सहभागितां समाचरितवती। तत्र राष्ट्रपतिवर्या उक्तवती यत् बुद्धेन विश्वाय सदैव शान्तिकरुणासन्देशाः प्रदत्ताः। सममेव राष्ट्रपतिना भारत-एशिया क्षेत्रयोः आध्यात्मिक सांस्कृतिके इतिहासे बौद्धधर्मस्य स्थानम् अद्वितीयं प्रतिपादितम्। When the world today is facing an existential crisis on many fronts, not only strife but also the climate crisis, your large community has much to offer to humankind. The various schools of Buddhism show the world how to counter narrow sectarianism. Their central message remains focused on peace and non-violence. If one word can capture the Buddha Dhamma, it has to be Karuna or passion, which is what the world needs today.
अष्टादशक्रमिकायाः लोकसभायाः प्रथमं शीतकालीनसत्रं नवम्बर् मासस्य 25 दिनाङ्कतः समारप्स्यते। अथ सत्रमिदं डिसेम्बर् मासस्य 20 दिनाङ्कं यावत् प्रचलिष्यति। राष्ट्रपतिना भारतप्रशासनस्य परामर्शानुगुणम् ऐषमः शीतकालीनसत्राय संसदः द्वयोः सदनयोः समाह्वानपरः प्रस्तावः अनुमतः। एतस्मिन् सत्रे अनेकानि महत्त्वपूर्णानि विधेयकानि उपस्थापयिष्यन्ते इति। झारखंड राज्ये आयोजयिष्यमाणं विधानसभा निर्वाचनप्रचारमुद्दिश्य गतदिने वरिष्ठः भाजपेति दलस्य नेता राजनाथ सिंहः रांचीनगरे एकां जनसभां सम्बोधितवान्। सः तत्र राज्ये हेमन्तसोरेन प्रशासनं भृशं समालोचितवान्। सः उक्तवान् यत् हेमन्तसोरेनः केवलम् एकः प्रस्तावकः आसीत् इति। झारखंड मुक्ति मोर्चा के सरकार के जो मुख्यमंत्री थे हेमंत सोरेन जी, उनके जो एक प्रस्तावक थे मंडल मुर्मू, प्रस्ताव किया था कि चुनाव लड़ेंगे, लेकिन हवा का रुख देखते हुए मंडल मुर्मू ने फैसला कर लिया कि हम प्रस्तावक से अपना नाम वापस लेते हैं और भारतीय जनता पार्टी का हम समर्थन करते हैं। मंडल मुर्मू ने इस बात को समझ लिया कि अब झारखंड मुक्ति मोर्चा की नैया डूब रही है। दीपावली का त्योहार अभी अभी गुजरा है। इनके बारे में यदि कहना हो, झारखंड मुक्ति मोर्चा, कांग्रेस, आरजेडी, तीनों के बारे में कहना चाहूंगा तो ये सभी दिवाली के दगे हुए पटाखे हैं। तावत् झारखंड राज्ये उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः अपि अनुक्रमं जनसभाः समाचरति। एतस्मिन् हि क्रमे असौ जमशेदपुर नगरे निर्वाचन जनसभां सम्बोधितवान्। विपक्षिदलं च तत्र समाक्षिप्तवान्। अत्रान्तरे तेन राष्ट्रीय जनतांत्रिक संयुति दल समर्थने मतदानार्थं जनाः अध्यर्थिताः। कांग्रेस, आरजेडी, झारखंड मुक्ति मोर्चा का ये गठबंधन जो झारखंड के अंदर है, ये भ्रष्टाचार के फरिश्ते हैं। इन्होंने अपने शासनकाल में भ्रष्टाचार को पनपाया है और झारखंड में बालू माफिया, खनन माफिया, भू माफिया, कोल माफिया, लैंड माफिया और अब तो बांग्लादेशी घुसपैठियों को, रोहिंग्या को यहां पे घुसा करके झारखंड मुक्ति मोर्चा की सरकार ने यहां पे लब जिहाद और लैंड जिहाद को भी यहां पर डेमोग्राफी चेंज करने की एक साजिश का हिस्सा बना दिया है। महाराष्ट्र विधानसभा निर्वाचनमुद्दिश्य अद्य अनेके वरिष्ठनेतारः निर्वाचनप्रचारं कुर्युः। एतस्मिन् क्रमे कांग्रेस दलस्य राष्ट्रीय अध्यक्षः मल्लिकार्जुन खड़गे इत्येषः अथ कांग्रेस नेता राहुल गान्धी नागपुरस्य दीक्षा भूमौ निजदलस्य प्रत्याशी समर्थने जनसभाद्वयं सम्बोधयेताम्। सममेव राहुल गान्धी तत्र बान्द्रा कुर्ला संकुले समायोज्यमानायां महाविकास आघाड़ी इत्येतस्याः जनसभायाम् अपि सम्मिलितः भवेत्। एतदतिरिच्य एनसीपी एसपी इति दलाध्यक्षः शरद पवारः अथ शिवसेनायाः उद्धव ठाकरेः अपि प्रचारं करिष्यतः। अत्र क्रमे तावत् महाविकास आघाड़ी इति संयुतिः अद्य स्वीयं घोषणापत्रं प्रकाशयेत्। आगामी वर्षे तीर्थराजे प्रयागे आयोक्ष्यमाणाय महाकुंभाय विविधाः सज्जताः समारब्धाः सन्ति। भारतीय रेलवे विभागेनापि स्वस्तरे सुरक्षायाः विशेषव्यवस्थापरा योजना कल्प्यमाना अस्ति। महाकुंभः भव्यः, दिव्यः, सुरक्षितः च भूयात् इत्येतदर्थं हि अस्ति प्रशासनस्य मुख्यं लक्ष्यं। महाकुंभे न केवलं मेलकक्षेत्रे अपि तु रेलस्थानकेषु अपि सुरक्षाव्यवस्थायाः विशेषव्यवस्था क्रियमाणा अस्ति। महाकुंभे प्रायः 10 कोटि संख्याकाः श्रद्धालवः रेलयानैः आगच्छेयुः इति अनुमानमस्ति। प्रयागराज रेलमण्डलद्वारा महाकुंभावधौ रेलस्थानकेषु सुरक्षादृशा प्रथमवारं सीसीटीवी अथ एफआर इति चलचित्रग्राहकयन्त्राणि स्थाप्यन्ते। अवधेयं यत् सुरक्षादृशा योज्यमानानि एतानि यन्त्राणि डिसेम्बर् मासं यावत् यथायथं स्थापितानि भवेयुः इति। क्षयरोगात् नागरिकाणां रक्षार्थं प्रशासनं सर्वविधं प्रयत्नं कुर्वत् अस्ति। एतस्यां हि दिशि विश्वस्वास्थ्यसङ्घटनेन अनतिचिरम् एव ऐषमः
वैश्विकक्षयरोगप्रतिवेदनं प्रकाशितमस्ति। विश्वस्वास्थ्यसङ्घटनेन अत्र प्रतिवेदने भारतेन विहितान् प्रयासान् अभिलक्ष्य सन्तोषः प्रकटितः, अथ च देशाः अन्ये एतैः प्रयासैः अभिप्रेरिताः भवेयुः इत्यपि परामर्शविशेषः ख्यापितः। वस्तुतः केन्द्रप्रशासनस्य सततप्रयत्नैः देशे क्षयरोगस्य प्रकरणानि न्यूनानि जातानि सन्ति। क्षयरोगस्य प्रकरणानां समग्राकलनानां विषये यदि विविच्यते तर्हि 15,200तमाब्दतः एतेन रोगेण पीडितानां रोगिणां संख्या निरन्तरं न्यूनी भवति इति तथ्यं समक्षमायाति। यतः प्रशासनं न केवलं रोगिणः आलक्ष्य जागरूकताभियानं प्रवर्तयति, अपि तु प्राशासनिकौषधालयेषु क्षयरोगिभ्यः निःशुल्कौषधानि अपि प्रददाति। प्रसिद्धायाः गायिकायाः शारदा सिन्हा इत्येतस्याः इहलोकयात्रा सम्पन्ना। असौ कतिपयेभ्यः दिनेभ्यः एम्स इति अखिलभारतीयायुर्विज्ञानसंस्थाने उपचाररता आसीत्। मंगलवासरे अर्थात् गतरात्रौ तस्याः निधनं जातम्। बिहारप्रदेशीया स्वरसाम्राज्ञी असौ स्वजीवनयात्रायाः 2070तमे वर्षे अन्तिमश्वासं स्व्यकरोत्। तदीयः अन्तिमसंस्कारः राजकीयसम्मानेन सह पटनानगरे करिष्यते। अवधेयं यत् पद्मविभूषणेन सम्मानितायाः शारदा सिन्हा इत्येतस्याः निधनेन देशस्थाः किं वा विदेशस्थाः सर्वेपि जनाः शोकान्विताः सन्ति। एतस्मिन् च अवसरे देशस्य वरिष्ठजनाः किञ्च गणमान्याः जनसञ्चारमाध्यमेषु शोकसन्देशान् लिखन्तः सन्ति। शारदा सिन्हा सूर्यषष्ठीमहापर्वणः गीतैः ख्यापितं गता आसीत्। तस्याः प्रयासः भवति स्म यत् प्रतिवर्षं सूर्यषष्ठीमहापर्वणि स्वगीतम् एकं प्रकाशितं कुर्यात्। तस्याः पुत्रः अंशुमान् सिन्हा संसूचितवान् यत् अस्वास्थ्ये सते अपि तदीया माता छठ इति सूर्यषष्ठीमहापर्वणि गातुम् इच्छति स्म। अथ च यदा असौ चिकित्सालये उपचाररता आसीत् तदा दुखवा मिटाई छठी मैया इति गीतं प्रकाशितं गतम्। तत्रैव छठ इति सूर्यषष्ठीमहापर्वणः अद्य द्वितीयं दिनमस्ति। अथ एतस्य पर्वणः द्वितीयदिने खरना इति महत्त्वपूर्णविधिः परिपाल्यते। खरना इति शब्दस्य अर्थः भवति शुद्धता। मान्यतानुसारम् एतस्मिन् एव दिने छठी मैया इत्येतस्याः आगमनं भवति। तदनन्तरम् एव व्रताचारिणः 36 होरात्मकं निर्जलोपवासं समारभन्ते। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।